पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। गतसप्ताहे आरम्भं कृतवन्तः। तत्र सुन्दरकाण्डस्य प्रथमश्लोकमेव वयं पठितवन्तः। तत्र सः हनुमान् तत्र रावणनीतायाः सीतायाः पदम् अन्वेष्टुं सः चारणाचरिते पथि सः ईश इति। सो गतसप्ताहे यदा अहं वदामि स्म तदा ईश इति क्रियापदं तत्र इच्छार्थे इषु इच्छार्थे भवति इति कृत्वा सः अन्वेष्टुम् इष्टवान् इति अहं तत्र उक्तवान्। अहं चिन्तयामि तत्र तत्र अहं चिन्तयामि तत्र एकक्षणं तत्र किमर्थम् इत्युक्ते मम भ्रमः आगतः। च पर्वतम् सो प्रायः तत्र अहं तु एष इति तत्र गतवान् इत्यर्थे अपि भवति। इत्युक्ते भिन्नः धातुः, सः अपि धातुः इष इति एव भवति, परन्तु तत्र तु लिट्लकारे तत्रापि एष इत्येव भवति। अहं गतवान् इति तत्र तद् सः अर्थः स्यात् इति कृत्वा इदानीं भवतां यत् यूट्यूब् मध्ये अहं प्रेषितवान् किल लिङ्क्, तत्र डिस्क्रिप्षन् मध्ये तथैव लिखितवान् अस्मि। सो तत्र मम किञ्चित् भ्रमः वर्तते। तत्र एष इत्यत्र तथा सः कर्तुम् इष्टवान् इति वा अथवा सः तत् कर्तुं गतवान् इति वा तत्र। सो अहं किञ्चित् इत्युक्ते पठनादिकं कृत्वा इतोपि स्पष्टतया किम् इति अहं सूचयामि तत्र। हा सो तर्हि महोदय इत्युक्ते नावगतं तत्र भ्रमः कुत्र वर्तते इति। भ्रमः किमर्थम् इत्युक्ते प्रथमं तु रूपं समानम् एष इति तदेकं। द्वितीयं भवति अन्वेष्टुं गतवान् अपि समानार्थः, अन्वेष्टुम् इष्टवान् तत्रापि इत्युक्ते किं वदामः तत्र सन्दर्भः तत्र अन्वेति स्थानद्वये अपि इष्टवान् गतवान् इति। तत्र भ्रमः कुत्र इत्युक्ते चारणाचरिते पथि सः तत्र अथवा एतद् भवितुमर्हति प्रायः। सत्यम्, इदानीं भवान् यत् उक्तवान् तत्र एतद् भवितुमर्हति। रावणनीतायाः सीतायाः पदं तत्र तु न पदं खलु। प्रायः पदम् एव, पदं नाम स्थानम् इति अर्थः। अन्वेष्टुं चारणाचरिते पथि तत्र एषः ईश। शत्रु हा एषः शत्रुकर्षण। तत्र अत्र क्रियापदं न वर्तते इति वदन् अस्ति वा? न न न न क्रियापदमस्ति। ईश इति क्रियापदं लिट्लकारे ईश इति क्रियापदम्। ईश इति क्रियापदं, परन्तु ईश इति तत्र ईश इति धातुः तत्र भिन्न धातुत्रयं वर्तते। एकः धातुः इषु इति तत्र इच्छति इति अस्ति किल, इच्छार्थे। अन्यः अपि अस्ति इष् इति भवति, तत्र तु गच्छति इत्यर्थे भवति। धातुद्वयस्य अपि लिट्लकारे ईश इत्येव अर्थः। लट्लकारे तु रूपं भिन्नं भवति, परन्तु लिट्लकारे इत्युक्ते वर्तमाने इच्छति इति एकत्र, अन्यत्र अन्यत् किमपि भवति, इषति वा किमपि भवति तत्र। तत्र अपरमपि अस्ति, प्रायः इच्छति इति अस्ति किल, छ इति अस्ति किल,
तथा अन्यक्रियापदानि कानि यत्र वर्तमानकाले लट्लकारे यथा इच्छति इति अस्ति तथा छ इति यत्र श्रूयते अन्यक्रियापदद्वयं किं क्रियापदत्रयं तथा वर्तते किं पृच्छति पृच्छति अस्तु इच्छति पृच्छति गच्छति गच्छति सम्यक् इतोपि एकमस्ति धनिकः तत्र निर्धनाय किञ्चित् धनं यच्छति यच्छति ददाति इत्यर्थे भवति सो अत्र किमस्ति पृच्छति इच्छति गच्छति यच्छति एतेषु धातवः कः पृच्छति अस्ति किल तत्र पृच्छ्यते एव अर्थः तत्र चकारः अस्ति एव इच्छति इषु इति अर्थः तत्र इषु तत्र देयर इज नो च इन धातु गच्छति धातुः कः गम इति धातुः देयर इज नो च मकारः गम यच्छति कः धातुः यम मकारः सो इत्युक्ते औट् ऑफ दिस फोर पृच्छति इच्छति गच्छति यच्छति which is the odd man out पृच्छति किमर्थम् इत्युक्ते धातौ छ इति अस्ति एव सो विल रिमूव इट तेन किं जातम् इच्छति यच्छति क्षम्यताम् इच्छति गच्छति अनन्तरं किम् उक्तवान् क्षम्यताम् इच्छति गच्छति यच्छति इति एतेषां धातवः के इषु गम यम तत्र किं भवति अत्र किमस्ति लट्लकारे सर्वत्र किं भवति लट्लकारे चकार आगच्छति किल आम् अवगच्छन्ति हरि ओम श्रूयते वा श्रूयते श्रूयते किल मम ध्वनिः तत्र आं महोदय ओके I was wondering whether मम एतद् कृतं वा इति तत्र सो तत्र तत्र शकारस्य स्थाने चकारः आगच्छति किल सो तदर्थमेव सः पाणिनिः किं कृतवान् सः एवं एकं सूत्रं रचितवान् एतन्निमित्तमेव त्रयाणां कृते एव पश्यतु किं कृतवान् इति पश्यतु तत्र अहं जूम् चाट् मध्ये योषितवान् किम् अस्ति ईषु गमि गम गमि यमां छः इति सो इषु इति धातुः गमि इति धातुः गम तत्र गमि यमां सो यम् इति धातुः एतेषां तत्र छः इति आदेशः तन्नाम इषु इति अस्ति किल शकारस्य स्थाने छकारः आगच्छति गम इति अस्ति मकारस्य स्थाने छकारः आगच्छति यम् इति अस्ति तस्य स्थाने पुनः मकारः आगच्छति छः आगच्छति तेन किं भवत् इच्छति गच्छति यच्छति इति अभवत् परन्तु सः तु पृच्छति तत्र न लिखति किमर्थं तत्र तु चकारः अस्ति एव लट्लकारे सो दिस् इस् वाट् प्रज्ञा and then उज्ज्वल भवन्तौ रिवर्स् इंजिनियरिंग इति वदन्ति किल एतदेव सः सो पदानि कथं सन्ति इति ज्ञात्वा तदनुगुणं सः सूत्रं रचितवान् एतदेव पाणिनि करोति अन्यत् किमपि न सो यथा पदानि सन्ति तत्र व्याकरणं तेन रचनीयं किल इत्युक्ते सूत्राणि तदर्थमेव सः एवम् एकं सूत्रं स्पेसिफिकली ओन्ली फॉर दिस एकं सूत्रम् अस्ति येषु गमीयामां
छः इति तत्र भवतु नाम सो लेट्स् गो बैक टु अस्माकं तत्र श्लोकः यः अस्ति तत्र एषा इति तत्र इच्छति इष्टवान् इति अथवा गतवान् इति भवति अहं किं करोमि तत्र प्रायः इष्टवान् एव स्यात् पुनः अहं एकवारं सम्यक् रीत्या पठित्वा तत् करोमि इदानीं द्वितीयः श्लोकः श्लोकसङ्ख्या एषः सिद्धार्थः यत् प्रेषितवान् तत्र तु पञ्चम तत्र काण्डे इत्युक्ते सुन्दरकाण्डे प्रथमसर्गे एकशत अष्टा अष्टनवतिः अष्टनवतितमः श्लोकः इति सः वदति परन्तु अत्र गीताप्रेस् सुन्दरकाण्ड एतदस्ति किल अत्र तु सः श्लोकः यत् सः सूचितवान् तत्तु 198 नास्ति 201 अस्ति सो अहं श्लोकं वदामि भवन्तः लिखन्तु अस्तु वा आम् सो लिखन्तु यस्य त्वेतानि चत्वारि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यम् धृतिर्दृष्टिर्मतिर्दाक्ष्यम् स कर्मसु न सीदति स कर्मसु न सीदति इति श्लोकः पुनः एकवारं वदामि भवन्तः तद् लिखन्तु सम्यक् रीत्या यस्य त्वेतानि चत्वारि यस्य त्वेतानि चत्वारि वानरेन्द्र वानरेन्द्र यथा त्वया क्षम्यतां यथा तव न त्वया न क्षम्यतां मम दोषः तव यथा तव पुनः वदामि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर् धृतिर् धृतिर्दृष्टिर् दृष्टिर्मतिर्दाक्ष्यम् पुनः वदामि धृतिर्दृष्टिर्मतिर्दाक्ष्यम् स कर्मसु न सीदति इति तत्र तो रामायणे सुन्दरकाण्डे इत्युक्ते तत्र पञ्चमं काण्डं प्रथमसर्गः गीताप्रेस् अनुगुणं तत्र एकाधिकद्विशततमः श्लोकः पुनः वदामि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यम् स कर्मसु न सीदति इति श्लोकः सो अहम् एतं श्लोकम् अत्र जूम् चाट् मध्ये योजयामि भवन्तः दृष्ट्वा करेक्षन् कुर्वन्तु अस्तु वा एकक्षणम् अत्र एतद् लिखामि पञ्चमं काण्डं प्रथमः सर्गः तत्र एकाधिकद्विशततमः श्लोकः द्रष्टुं शक्नुवन्ति वा जूम् चाट् मध्ये सो कृपया करेक्षन् कुर्वन्तु यत्र यत्र दोषः तत्र तत्र -0.1
तत्र महोदय द्वितीयपदे सकारनन्तरं सशब्दस्य सकारस्य अनन्तरं विसर्गः भवेत् वा? हा, विसर्गः कदाचित् भवति, कदाचित् न भवति। हम्म? भवति एव इति मन्ये। हा, का इति अस्ति। ककारस्य पूर्वं तस्य लोपः न। सत्यं। अस्तु। सो तर्हि वयम् एकैकं पादं स्वीकृत्य पदानि कानि इति वदामः, अस्तु वा? उज्ज्वल, भवान् वदति वा प्रथमपादस्य पदानि कानि? आं महोदय। प्रथमपादस्य पदानि यस्य द्वेतानि एकम् एकं त्वेतानि इति अस्ति। द्वेतानि ओके एकं न, तत्र किं कति पदानि, एकमेव पदं वा अथवा किं? द्वे पदद्वयं द्वे किं? द्वे द्वे तानि तु तु एतानि। तु एतानि ओके तत्र तु उ इति एतानि अस्ति किल, उकारस्य स्थाने तु एतानि मकारः, एण्ड् सन्धिः तत्र। सन्धि यस्य हा, तु एतानि तानि चत्वारि चत्वारि इति तत्र चत्वारि पदानि। चत्वारि चत्वारि इति चत्वारि पदानि। यस्य तु एतानि तु एतानि चत्वारि। प्रज्ञे, द्वितीय। वानरे वानरेन्द्र यथा तव। तव पदत्रयं तत्र। सम्यक्। ऋषभ, तृतीयपादस्य। धृतिः, दृष्टिः, मतिः, दाक्ष्यं। दाक्ष्यं तत्र चत्वारि तत्र भवति। उत्तमं। तत्र उज्ज्वल, भवान् वदतु तत्र चतुर्थे पादे किम् अस्ति? सः कर्मसु न सीदति सः कर्मसु न सीद नासीदति। पद पद चत्वारि पदानि चत्वारि पदानि। सः कर्मसु नासीदति इति तत्र भवति। सम्यक्, उत्तमं। तर्हि वयम् एकैकं पादं स्वीकृत्य तत्र तत्र किं वदामः, तत्र प्रतिपदं कीदृशं पदम् इति वदामः। यस्य यस्य इति कीदृशं पदं जानीमः। यः इति भवति किल, यः सः। सो यस्य तत्र षष्ठी, यद् दकारान्तः पुल्लिङ्गः, यद् शब्दः षष्ठी विभक्तौ एकवचने यस्य। तु इति कीदृशं पदं? तु इति कीदृशं पदम्? अव्ययपदम्। अव्ययं। कृदन्ते तद् अव्ययं, सामान्य अव्ययं। एतान् अव्ययम् अर्थं किम् अव्ययम् अर्थं किं महोदय अव्ययं नाम, उदाहरणम् अपि, च, एव, एवम् इत्यादीनि पदानि सन्ति किल। इति अपि पदम् इत्यादीनि पदानि तत्र तेषां रूपाणि समानानि भवन्ति। तेषु लिङ्गेषु, सप्तसु विभक्तिषु, त्रिषु वचनेषु अपि। इत्युक्ते यथा रामः, रामौ, रामाः इति रूपभेदः भवति, तथा अव्ययानां रूपभेदः न भवति। अस्तु तथा एतानि, अत्र एतदित्येव शब्दः, परन्तु नपुंसकलिङ्गे भवति। तत्र यस्य तु एतानि चत्वारि, तत्र तु एतानि इति का विभक्तिः? कस्य पदस्य महोदय? यस्य तु एतानि चत्वारि इति अस्ति। एतानि इति पदस्य
विभक्तिः का? प्रथमा विभक्ति। हाँ, प्रथमा विभक्तिः तथा द्वितीया विभक्तौ अपि समानं रूपं, परन्तु अत्र तु प्रथमा विभक्तिः। यस्य तु एतानि चत्वारि, तत्रापि चत्वारि, रेफान्तः, रेफान्तः चतुर् शब्दः नपुंसकलिङ्गे तत्र चत्वारि इति तत्र नित्यबहुवचनं चत्वारि इति। एतानि चत्वारि वानरेन्द्र, सो यथा हे वानर तथा वानरेन्द्र, वानराणाम् इन्द्रः संबोधने तत् प्रथमा विभक्तिः एकवचने, हे वानरेन्द्र यथा तव सन्ति यस्य एतानि चत्वारि, तानि चत्वारि कानि? धृतिः। धृतिः इत्युक्ते किं? धृतिः इत्युक्ते किम्? आङ्ग्लभाषायां तदतु चिन्ता नास्ति। like patience, determination. रेसोल्यूशन्, स्टेड्फास्ट्नेस् इत्यादिकं तत्र सम्यक्। दृष्टिः इत्युक्ते किम्? दृष्टिः इत्युक्ते किम्? सैट्। सैट् इति सामान्यं, परन्तु दृष्टिः इत्युक्ते तत्र सम्यक् अवगच्छति, सीयिङ्ग् अण्ड् व्यूयिङ्ग् अण्ड् बीङ्ग् Vision. एबल् टु अण्डर्स्टाण्ड् इति अस्ति किल, तद् सीयिङ्ग् नाम इट् बिकम्स् ऋषभस्य मेडिकल् थिङ्ग्, जस्ट् सीयिङ्ग्, परन्तु अत्र सीयिङ्ग् नाम we will to understand, right, perceive, तथा किम् उत्तमं किम् अनुत्तमं, विजन् इति वदामः किल, तद् सत्यं, विजन् अपि सीयिङ्ग् इत्यर्थे भवति, परन्तु विजनरी इति वदामः किल, तद् यः तत् कर्तुं शक्नोति तत्र। धृतिः, दृष्टिः, मतिः। मतिः इति जानन्ति, यस्य प्रज्ञा इत्यादिकं सम्यक् अस्ति। दाक्ष्यम् इत्युक्ते किम्? दक्षः इति जानन्ति वा भवन्तः? दक्षः इति इत्युक्ते सः सम्यक् रीत्या कार्यं कर्तुं शक्नोति सः इति। सामर्थ्यः। सामर्थ्यवान् इति, यत्किमपि कार्यं कर्तुं सामर्थ्यवान् सः इति। सो एवं धृतिः, दृष्टिः, मतिः, दाक्ष्यम्, एतानि चत्वारि अथवा एते चत्वारः गुणाः यस्मिन् सन्ति अथवा यस्य भवन्ति, यथा तव हे वानरेन्द्र इत्युक्ते हनुमतः एतानि चत्वारि सन्ति एव, तदर्थमेव। तर्हि सः इत्युक्ते तादृशः जनः कर्मसु नासीदति। सो धृतिः, दृष्टिः, मतिः, अत्र त्रयमपि तत्र लिङ्गं किम्? लिङ्गं किम्? स्त्रीलिङ्ग, ह्रस्व इकारान्त स्त्रीलिङ्ग। सत्यं। तत्र कश्चित् प्रत्ययः तत्र आगच्छति। पूर्वमपि उक्तवान् आसम्, तत्र कश्चित् कृत् प्रत्ययः एव आगच्छति। सः प्रत्ययः कः? अहं लिखितवान् इदानीं, तिन् इति प्रत्ययः। सो मतिः, बुद्धिः, श्रुतिः, स्मृतिः, गतिः, प्रगतिः, विगतिः इत्यादिषु सर्वत्र तिन् इति प्रत्ययः। परन्तु तिन् प्रत्ययेन किं भवति? सर्वदा स्त्रीलिङ्गे एव भवति। इकारान्तः, ह्रस्व इकारान्तः, ह्रस्वः इकारान्तः स्त्रीलिङ्गशब्दः तत्र। सो अत्रापि तथैव धृतिः, दृष्टिः, मतिः, परन्तु दाक्ष्यमिति भिन्नं। तत्र तु अकारान्तः दाक्ष्यशब्दः नपुंसकलिङ्गे, यथा वाहनं तथा। अस्तु, दाक्ष्यम्। सः, सो यः, सः, यस्य स, तत्र यः भवति चेत् तत्र सः आवश्यकमेव वाक्ये, नो चेत् वाक्यं सम्पूर्णं न भवति। या, सा, यत्, तत्, तथा। सः कर्मसु, कर्मसु किं लिङ्गम्? नपुंसकलिङ्गम्। नपुंसकलिङ्गम्। नपुंसकलिङ्गं, सत्यं।
कर्मन् शब्दः नकारान्त हाँ, कर्म नपुंसकलिङ्गः। नकारान्तः नपुंसकलिङ्गः कर्मन् शब्दः कर्म कर्म कर्मणि कर्माणि इति तत्र सप्तमी विभक्तौ कर्मसु इति बहुवचने भवति कर्मणि तत्र किं भवति कर्मणि कर्मण्योः कर्मसु इति भवति प्रायः सो एवं तत्र कर्मसु न इति कीदृशं पदम् उज्ज्वल इदानीमेव वयं चर्चितवन्तः कीदृशं पदम् अव्ययपदम्। अव्ययं भवति सो तत्र अव्ययं भवति सम्यक् कर्मसु सप्तमी विभक्ति वा अथवा सप्तमी विभक्तिः बहुवचनं कर्मसु सः भिन्नानि कर्माणि करोति तेषु इति अर्थः कर्मसु न सीदति सीदति इत्युक्ते किं न सीदति सीदति इत्युक्ते किम् आङ्ग्लभाषायां अस्तु आङ्ग्लभाषा वदतु चिन्ता नास्ति तथैव एकः श्लोकः भगवद्गीतायां वर्तते सीदन्ति मम गात्राणि अर्जुनः वदति सीदन्ति सत्यं सत्यं तत्र इत्युक्ते यदा पतति सीदति इति भवति तत्र तु तत्र इत्युक्ते सः भिन्नाः अर्थाः सः तस्य एतद् किं वदामः उत्साहः न भवति कार्ये इत्यादिकं सो तथा तत्रापि प्रायः भिन्नाः इत्युक्ते चिन्तयामि धातुद्वयं स्यात् परन्तु मुख्यतया तत्र सीदति इत्युक्ते सः एतेषु तस्य उत्साहः न भवति सः सम्यक् रीत्या न चिन्तयितुं शक्नोति खिन्नः भवति इत्यादिकं न सीदति इति सीदति इति खिन्नः भवति इति न सीदति खिन्नः न भवति अनुत्साही न भवति इति अर्थः उत्साही भवति इति अर्थः सो यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सः कर्मसु न सीदति स कर्मसु न सीदति इति श्लोकः सो तर्हि वयं वदामः श्लोकं उज्ज्वल भवान् वदति वा श्लोकम् आम् महोदय यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति धृतिर्दृष्टिर्मतिर्दाक्ष्यं दाक्ष्यम् अहं प्रथमे द्राक्ष्यं लिखितवान् न दाक्ष्यं दक्ष दक्षतायाः भावः दाक्ष्यम् इति भवति पुनः वदतु यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति उत्तमं प्रज्ञे यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति ऋषभ यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सः कर्मसु न सीदति सम्यक् उत्तमं सो तर्हि प्रश्नः वर्तते तर्हि चतुर् शब्दः अस्ति किल तस्य रूपः तस्य विशेषणस्य उपरि सिद्धः भवति वा एकरीत्या सत्यं तद् सर्वनामवत् तस्य भवति विशेषणत्वेन भवति परन्तु त्रिषु लिङ्गेषु अपि भवति तत्र चतस्रः इति स्त्रीलिङ्गे चत्वारि इति नपुंसकलिङ्गे चत्वारः इति पुल्लिङ्गे भवति परन्तु सामान्यतया
प्रथमाविभक्तौ द्वितीयाविभक्तौ तथा भेदः परन्तु अनन्तरं सामान्यतया सामान्यं भवति चतुर्भ्यः चतुर्णां चतस्राणाम् इति तत्र भवति किञ्चित् सो तत्र षष्ठी सप्तमी रूपेषु किञ्चित् भेदः परन्तु प्रायः तृतीया चतुर्थी पञ्चमी तत्र सामान्य इत्युक्ते समानरूपम् चतुस्रुभ्यः क्षम्यतां तत्र सत्यं तत्रापि अस्ति सत्यं सत्यम् अहं सम्यक् न उक्तवान् तत्र चतुस्रुभ्यः इति तत्रापि पञ्चम्यामपि तत्र भवति तत्र सो तत्र एकक्षणं तत्र वदामि इदानीमेव तत्र चतस्रः एकमेव रूपं चतुस्रुभ्यः चतुस्रूणां चतुस्रुषु इति स्त्रीलिङ्गे भवति परन्तु पुल्लिङ्गे तु तत्र चतुरः इति भवति द्वितीयविभक्तौ चतुर्भ्यः चतुर्णां चतुर्षु इति अनन्तरं नपुंसकलिङ्गे तु केवलं प्रथमा द्वितीया तत्र भेदः चत्वारि इति अन्यत्र सर्वत्र यथा पुल्लिङ्गे भवति तथा रूपाणि आम् अस्तु महोदय अस्तु तर्हि अस्मिन् सप्ताहे मम अन्यत् मेलनम् अस्ति अहं विस्मृतवान् अद्य इदानीं 7:00 मेलनस्य आरम्भः जातः तर्हि अहं चिन्तितवान् बुधवासरे अन्यत् किमपि मेलनं नास्ति इति परन्तु अन्यत् किमपि मेलनम् आगतं तत्र गन्तव्यं तत्र किं वदामि एतस्य श्लोकस्य पुनः अभ्यासं कुर्वन्तु गत सप्ताहे यं श्लोकं वयं पठितवन्तः प्रायः कण्ठस्थीकृतवन्तः स्युः भवन्तः यदि न कण्ठस्थीकृतवन्तः तं श्लोकम् एतं श्लोकं च तत्र गतसप्ताहे किं ततो रावणनीतायाः सीतायाः शत्रुकर्षणः ईश पदमन्वेष्टुं चारणाचरिते पथि इति तत्र प्रथमश्लोकः अद्य वयं यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं स कर्मसु न सीदति इति द्वितीय अद्यतनश्लोकः श्लोकद्वयमपि भवन्तः कृपया कण्ठस्थीकुर्वन्तु सम्यक् भवति अस्तु वा अनन्तरं तत्र वयं पदविभागं कृतवन्तः किल टेबल कृत्वा प्रथमाविभक्त्यन्त्यानि कानि द्वितीयविभक्त्यन्त्यानि कानि अन्यविभक्त्यन्त्यानि कानि कृदन्तेतरव्ययानि कानि अनन्तरं क्रियासूचकानि कानि एवं इन् 5 कालम्स् लिखामः इति उदाहरणं यस्य इति अस्ति विच कालम् इट विल कम टू अन्यविभक्त्यन्त्यानि बिकॉज इट्स षष्ठी विभक्ति सो अन्यविभक्त्यन्त्यानि सो प्रथमा विभक्ति कालम 1 द्वितीय विभक्ति कालम 2 एवरीथिंग एल्स कालम 3 कृदन्तेतर अव्ययानि कालम 4 क्रियासूचकानि इत्युक्ते क्रियापदं प्लस कृदन्तपदं द्वयमपि तत्र आगच्छति तु कुत्र आगच्छति उज्ज्वल अव्ययानि कृदन्तेतर अव्ययानि एतानि कुत्र आगच्छति प्रज्ञे प्रथमा कालम 1 चत्वारि अपि कालम 1 वानरेन्द्र कुत्र आगच्छति ऋषभ अन्यविभक्त्यन्तानि संबोधन प्रथमा किल प्रथमा विभक्ति तत्र आगच्छति संबोधना अपि प्रथमा विभक्तिः एव केवलं संबोधना इति तत्र किं वदामः प्रिफिक्स् तत्र योजयामः तावदेव उज्ज्वल यथा अव्यय कालम 4 प्रज्ञे तव
पंच sorry, अन्यविभक्त्यन्तानि अन्य विभक्त्यन्तानि right? धृतिः दृष्टिः मतिः दाक्ष्यं सर्वमपि प्रथमाविभक्तमस्ति प्रथमकालमध्ये आगच्छति सः प्रथमाविभक्तिः कर्मसु सप्तमीविभक्तिः तृतीयकालं न उज्ज्वल कुत्र आगच्छति न इति अव्यय तत्र कालं 4 सीदति क्रियासूचकं क्रियापदं तथा सो कृत्वा अनन्तरम् अन्वयः कथं सीदति कः सीदति सः सीदति परन्तु एक्चुअली कः न सीदति नः कः सीदति सः सीदति कः न एक्चुअली यदा कदापि नकारात्मकं भवति वयं तत्र योजयामः एव आरम्भे एव न सीदति इत्येव वदामः न सीदति कः न सीदति सः न सीदति सः कुत्र न सीदति सः कर्मसु न सीदति तर्हि सः इति अस्ति कः यस्य एतानि चत्वारि सन्ति सः इति अर्थः तत्र चत्वारि कानि धृतिः यस्य धृतिः अस्ति सः न सीदति यस्य दृष्टिः अस्ति सः न सीदति कर्मसु न सीदति यस्य मतिः अस्ति सः न सीदति यस्य दाक्ष्यम् अस्ति सः कर्मसु न सीदति अनन्तरं तत्र अन्यानि पदानि योजयामः हे वानरेन्द्र यथा तव चत्वारि एतानि चत्वारि तत्र सन्ति तथा यस्य एतानि यथा तव अस्ति सन्ति तथा यस्य सन्ति सः कर्मसु न सीदति इति अन्वयः अवगतवन्तः अवगतम् अस्तु प्रश्नः अस्ति कस्यापि नास्ति अत्र मङ्गलश्लोकं उक्त्वा समापयामः अस्तु वा प्रज्ञ भवती मङ्गलश्लोकं वदति वा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः सम्यक् तर्हि वयं पुनः अग्रिमसप्ताहे मिलामः